परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। सम्यक् विभज्यादराधे वाल्मीके वदनारविन्दकलितं रामायणाख्यं मधु जन्ममरणैः अत्यन्तसोपद्रवं संसारं सविहाय गच्छति गुमाने विष्णोः पदं शाश्वतं समाससंयोगं समनुरोहणवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरश्चवलं निशामयत्वं वाल्मीकिसम्भूत रामसागरगामिनी पुनातु भुवनं पुण्य रामायणमहानदी श्लोकसारजलाकीर्णं सर्गकल्लोलसङ्कुलं काण्डग्राहमहामीनं वन्दे रामायणानमं वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदप्राचेदसादासीत् साक्षात् रामायणात्मना वैदेहीसहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वासयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलं वामे भूमिसुधा पुरश्च हनुमाने पश्चात् सुमित्रासुरः शत्रुघ्नो भरतश्च पार्श्वयोः वायादिकोणेषु च सुग्रीवस्य विभीषणश्चैव राटे तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं नमोऽस्तु रामाय सलक्ष्मणाय वीर्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः सर्वारिष्टनिवारकम्